ज्ञानानन्दमयं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हेग्रीवमुपास्महे। इति श्रीवेङ्कटेश्वरष्टोत्तरशतनामस्तोत्रं। श्रीकान्ताय कल्याणनिधये निधेर्जनां श्रीवेङ्कटनिवासाय सायमङ्गलं। श्रीवेङ्कटाचलाधीशं श्रियाज्यातिरक्षसं सूतचेतसबन्धा श्रीनिवासमहं भजे। सूत सर्वार्थतत्त्वज्ञ सर्ववेदान्तपारगः येन चाराधितः सद्यः श्री वेङ्कटनायकः। भवत्यभीष्टसर्वार्थप्रदसब्रूहिनो मुने। एकपृष्ठः सदा सूतो जात्वा जात्वा दक्षिणा उवाच मुनिशार्दूलामिव इति वै मुनिः। अस्ति किञ्चित् ज्ञाद्गोप्यं भगवत्प्रीतिकारकं पुराशेषेण कान्तां कपिल मने। उवाच मुनिशार्दूलामिवाच इति वै मुनिः। अस्ति किञ्चित् ज्ञाद्गोप्यं भगवत्प्रीतिकारकं पुराशेषेण कान्तां कपिलाय महात्मने। नाम्नामष्टोत्तरं पुण्यं पवित्रं पापनाशनम् आदायेम पद्मानि स्वर्णादि सम्भवानि च। ब्रह्मादिपूर्वं यस्य श्रीमद्वेङ्कटनायकम् अष्टोत्तरशतैर्दिव्यैरामद्भिर्मुनिपूजितैः स्वावस्तं ब्रह्मा सर्वलोकपितामहः। भवद्भिरपि पद्मास्तसंशयाभिः तेषां शेषनगादीशां मानसोल्लोकधारणां नाम्नामष्टोत्तरं वक्ष्ये वेङ्कटाद्रिनिवासिनः। आयारोयदं पुंसां दण्डान्यसुखप्रदं ज्ञानप्रदाविशेषेण महदैश्वर्यकारकम् अक्षयेन्नावर्तिव्ये वेङ्कटेशपदाङ्कितैः। नाम्नामष्टोत्तरं वक्ष्ये ऋषिब्रह्मप्रतिष्ठितः। चन्द्रोऽनुष्टुप् तथा देवो वेङ्कटेशो हृदयात्मः। नीलघोक्षीरसम्भूत बीजमिच्छुच्युतैः श्रीनिवाससदा शक्तिर्हृदयं वेङ्कटाधिपः। विनियोगस्तथाभीष्टसिद्ध्यर्थे च निगद्यते। ॐ नमो वेङ्कटेशाय शेषाद्रिनिलयाय च वृषदुर्गोचरायाताभिष्टमे सततं नमः। सञ्जनगिरीशाय वृषाधिपते नमः। मेरुपत्रगिरीशाय सर्वस्व कर्मलोकनिवासाय श्रीनिवासाय मङ्गलम्। सुवत्सलास्तन्यस्तसेनापत्यपराय च रामाय पद्मनाभाय सदाभाय तथाय च सप्तवैकुण्ठलोकाय श्रीकुण्डलाय हरिचन्दनगोत्रेन्द्रस्व सततं नमः। शङ्कराचन्दनाचार्याय नमो नमः। पशुपरिसरत्रात्रे कृष्ण नमः। अग्निकन्यावृत्तिश्च वेङ्कटाय च सनकादिमहायोगी पूजिताय नमो नमः। सनकादिमहायोगी तत्त्ववैकुण्ठलोकाय देवयत्परमकान्तादित्यसङ्गतास्मे श्वेतद्वीपवसन्मुक्ता पूजिताङ्घ्रिवाय च शेषपर्वतरोपत्वा प्रकाशनपदाय स्थापिततरक्षाय तरक्ष चलनिवासिने मायागूढविमानाय गरुडस्कन्धवासिने अनन्तशिरसे नित्यम् अनन्ताय च ते नमः। अनन्ताचलनिलयाय च दामोदराय ते नित्यं नीलमेघनिवाय च ब्रह्मादिदेवदुर्दर्श ईश्वरूपाय ते नमः। वैकुण्ठागतसद्धेमानान्तर्गताय च अगस्त्याभ्यर्चिता जनकेष्टगोचराय च वासुदेवाय हरये तीर्थपञ्चकवासिने वामदेवाय प्रतिष्ठायाता जनकेष्टप्रदायिने मर्कटेन्द्र महाजात पुण्यप्रदाय च वाक्कृतब्रह्मदात्रे च चन्द्रलावण्यदायिने नारायणनगेशाय ब्रह्मकीर्तोत्सवाय च शङ्खचक्रवरानम्रालसत्कलथलाय च। ध्रुवन्मुखमदासक्ता विग्रहाय नमो नमः। केशवाय नमो नित्यं नीलमेघनिभाय च अच्युतार्थप्रदाते च विश्वतीर्थाय हरे। तीर्थस्वामी जनभीष्टप्रदायिने कुमार देवस संभीष्ट प्रदाय च वैकानसमुनिश्रेष्ठ पूजिताय नमो नमः। सिंहाचलनिवासाय श्रीमन्नारायणाय च सनिकेष्ट नीलकष्ठे नारसिंहाय नमो नमः। सद्भक्तनीलकण्ठाच्च नारसिंहाय नमो नमः। कृतायात रामाय कृतयात रामाय मत्स्यरूपाय ते नमः। दामोदर धूमे प्रधायिने श्रीधराय नमो नमः। कृताङ्क रामाय मत्स्यरूपाय ते नमः। पाण्डवारिप्रवर्ते च श्रीकराय नमो नमः। उपोत्प्रदेशस्थ शङ्करज्ञानमूर्तये रखलभस् खोकूल लक्ष्मीकृत तपस्विने लसलक्ष्मीकराम्भोजां दत्तकल्लाल सृजे।